पिता त्वमेव त्वमेव बन्धो च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरि श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं श्रीरामचन्द्रं भजे राधिका नायकं श्रीकृष्णचन्द्रं भजे ॐ जगने न जगमाय देवास्तानि धर्माणि प्रथमान्यासन्नः ते हनाकं महिमानः स्वचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसन्नसाहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरौ वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तदपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् पवनपुत्राय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात् नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणां परमेश्वर यानि यानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां वदे सहितं नमामि त्वमेव माता च पिता त्वमेव त्वमेव बन्धो च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरि श्रीधरं
जानकी नायकं श्रीरामचन्द्रं भजे राधिका नायकं श्रीकृष्णचन्द्रं भजे ॐ जगने न जगमाय सन्देवासानि धर्माणि प्रथमान्यासन्नः ते हनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसन्नसायिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरौ वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तदपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् पवनपुत्राय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात् नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणं परमेश्वर यानि कानि च पापानि जनमन्त्रकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां वदे सहितं नमामि त्वमेव माता च पिता त्वमेव बन्धो च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरि श्रीहरं माधवं गोपिकावल्लभं जानकी नायकं श्रीरामचन्द्रं भजे राधिका नायकं श्रीकृष्णचन्द्रं भजे ॐ जगने न जगमाय सन्देवासानि धर्माणि प्रथमान्यासन्नः ते हनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः ॐ
समे कामान् कामकामाय मह्यम् कामेश्वरौ वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तदपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् पवनपुत्राय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात् नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणं परमेश्वर यानि यानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां वदे सहितं नमामि त्वमेव माता च पिता त्वमेव बन्धो च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरि श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं श्रीरामचन्द्रं भजे राधिकानायकं श्रीकृष्णचन्द्रं भजे ॐ जगन्नेन जगमाय सन्देवासानि धर्माणि प्रथमान्यासन्नः ते हनाकं महिमानः स्वचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसन्नसायिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरौ वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते
प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् पवनपुत्राय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात् नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणं परमेश्वर यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां वदे सहितं नमामि त्वमेव माता च पिता त्वमेव बन्धो च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरि श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं श्रीरामचन्द्रं भजे राधिकानायकं श्रीकृष्णचन्द्रं भजे ॐ जगेन जगमय देवास्तानि धर्माणि प्रथमान्यासन्नः ते हनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसन्नसायिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरौ वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे
महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् पवनपुत्राय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात् नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणं परमेश्वर यानि कानि च पापानि जनमन्त्रकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां वदे।